वराह पुराणम् शततमोऽध्यायः जलधेनु दान विधिः तद्दान फलम् होतोवाच जलधेनुं प्रवक्ष्यामि पुण्येऽस्मि विधिपूर्वकम् गोचर्म मात्रं भूभागं गोमयेनोपलेपयेत् तत्र मध्ये तु राजेन्द्र पूर्णं कुम्भं च विन्यसेत् जलपूर्णं सुगन्धाढ्यं कर्पूरा गुरुचन्दनैः वासितं गन्धतो येन तां धेनुं परिकल्पयेत् वत्सं तथा परं कल्प्य जलेन परिपूरितं वर्धनीकं महाराज यन्त्रपुष्पैः समन्वितम् दोर्वाङ्कुरैरुपस्तीर्य स्रग्भिश्चैव विभूषितम् पञ्चरत्नानि निक्षिप्य तस्मिन् कुम्भे नराधिप मांसे मुशीरं कुष्ठं च तथा शैलेय बालुकम् धात्रे फलं सर्षपाश्च सर्वधान्यानि पार्थिव चतुर्दिक्ष्वपि पत्राणि चत्वार्येव प्रकल्पयेत् एकं घृतमयं पात्रं द्वितीयं दधि पूरितम् तृतीयं मधुनश्चैव चतुर्थं शर्करावृतम् सुवर्णमुखचक्षुंषे शृङ्गं कृष्णाङ्गरेषु च प्रशस्तपत्रश्रवणां मुक्ताफलमयेक्षणाम् ताम्रपृष्ठां कांस्यदोहां भर्भरोम समन्विताम् पुच्छं सूत्रमयं कृत्वा कृष्णाभरणघण्टिकां कम्बले पुष्पमालां च गुडास्यां शुक्तिदन्तिकां जिह्वां शर्करया कृत्वा नवनीतेन च स्तनान् इक्षुपादां तु राजेन्द्र गन्धपुष्पोपशोभिताम् कृष्णाजिनोपरि स्थाप्य वस्त्रेणाच्छादितां तु ताम् गन्धपुष्पैः समभ्यर्च्य विप्राय विनिवेदयेत् एवं धेनुं तदा दत्त्वा ब्राह्मणे वेदपारगे साधु विप्राय राजेन्द्र श्रोत्रियायाहि काग्नये तपोवृद्धाय पात्राय दातव्या च कुटुम्बिने यो ददाति नरो राजन् पश्यति शृणोति च प्रतिगृह्णाति यो विप्रः सर्वे मुच्यन्ते पातकात् ब्रह्मः पितृः गोग्नः सुरापो गुरुतल्पगः मुक्ता सर्वपापैस्तु गन्तारो विष्णो मन्दिरे विमुक्त सर्वपापैस्तु विष्णुलोकं स गच्छति योऽश्वमेधेन यजते समाप्त वरदक्षिणः जलधेनुं च यो दद्यात् सममेतन्नराधिप जलाहारस्वेकदिनं तिष्ठेच्च जलधेनुदः ग्राहकोऽपि त्रिरात्रं वे तिष्ठ
ते देवं न संशयः यत्र क्षीरवहनद्यो मधुपायसकर्दमाः यत्र चाप्सरसां गीतं तत्र यान्ते जलप्रदाः दाता च धापकश्चैव प्रतिग्राही च यो द्विजः सर्वपाप विनिर्मुक्तः विष्णुः सायुज्यमाप्नुयुः जलधेनो विधानं यः शृणुयात् कीर्तयेदपि सर्वपाप विनिर्मुक्तः स्वर्गमेति जितेन्द्रियः इति श्रीवराहपुराणे श्वेतविनीताश्वोपाख्याने जलधेनुविधेर्नाम शततमोऽध्यायः।